ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं। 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 ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं
शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं
शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं
शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं
ललितां भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं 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 भजामि देवी सततं शत्रुसंहारकारिणीं
ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीम् ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं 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 ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं
ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं ललितां सर्वशक्तिं च सर्वारिष्टनिवारिणीं भजामि देवी सततं शत्रुसंहारकारिणीं